नमस्कारः ई स्नातकोत्तर पाठशालायां भवतां हार्दिकं स्वागतम्। अद्य वयं ज्योतिषगणितस्य एकादशतमपत्रस्य सिद्धान्ततत्त्वविवेकस्य प्रथमखण्डस्य षोडशतमं पाठं बीजकर्मखण्डम् इति पठामः। बीजकर्म इत्याख्यः संस्कारः कश्चित् विशेषः शास्त्रेषु वर्ण्यते। तस्य विषये केच सिद्धान्ताः सन्ति, तेषां प्रतिपादनात्मकः अयं पाठः अस्माभिः पठ्यते। अस्य पाठस्य अध्ययनेन भवान् बीजकर्मसंस्कारं प्रतिपादयितुं निपुणो भविष्यति। भास्कराचार्यस्य मतं वर्णयितुं दक्षो प्रभविष्यति। श्रीपतेः मतं कथयितुं चतुरो भविष्यति। कमलाकरभट्टमते बीजकर्मखण्डनं निरूपयितुं सक्षमो भविष्यति। ब्रह्मगुप्तमतेऽपि बीजकर्मसंस्कारं वक्तुं चातुर्यमागमिष्यति। इदानीम् अस्य पाठस्य परिचयः। बीजकर्मसंस्कारे विविधानाम् आचार्याणां पृथक् पृथक् मतानि सन्ति। गणितगोलयोः सोपपत्तिकं करणं कथितं यत् बीजोपनीति रहित रहस्य प्रपञ्चनमिदं परिशिष्टं किञ्चिद् वक्तव्यम्। अत्र केचन बुधाभिमानिनो वदन्ति दृक्संवादार्थाः बीजोपनीतिः आगम एकशरणानाम् अनादरणीया इति। तत्तु तत्तद्गतिवशान्नित्यं यथा दृक्तुल्यतां ग्रह इत्यादि सूर्योक्तिविरोधात् आगवैकशरणानाम् आदरणीयमेव। अपरे तु अस्य क्वाचित् कविनियोगात् प्रयोजनमान्धं मन्यन्ते। तदपि दिभ्यादिकरणाम्नान प्रकरणविरोधात् उपेक्षणीयम्। केनचिदागमे सन्न न हि मध्याध्याये अस्य कथनं तिथ्याध्यानेनम् अनाम्नातम्। अन्ये तु स्पष्टीकरणं बीजपर्यन्तं मन्यन्ते। तदपि प्रामाणिकैः मध्यग्रह एव बीजोपनयस्य अनुष्ठानात् तथैव निबन्धनाच्च प्रतिक्षेप्यम्। इतरे तु अस्तु स्पष्टीकरणाय स्थिर बीजोपनयनात्रं तथापि न तस्य दृगैक्यमावश्यकमिति प्रत्यवतिष्ठन्ते। तदपि ग्रहाः यथा दृक्तुल्यतां प्रयान्ति तत्स्फुटीकरणमिति सूर्योक्तिविरोधात् असमञ्जसाकारकमिति। स्फुटक्रिया दृग्गणितैकृत्या इति पूर्वमेव यत् कथितं तत्र एके च बीजोपनयप्रयासभीताः तन्द्रालवो बीजोपनयागमस्य प्रक्षिप्तताम् आरोपयन्ति, तदपि अप्रमाण्यम् उररी चक्रुः। तन्मतं निर्बीजमेवेति नाद्रियामहे। यथाह ब्रह्मगुप्तः ज्ञातं कृत्वा मध्यं भूयोऽन्यदिने तदन्तरं भुक्तिः त्रैराशिकेन भुक्ता कल्पग्रहमण्डलानयनम् इति। ग्रहज्ञानप्रकारश्च गणिताधिकारे भगणवासनायां स्पष्टीकृतोऽस्माभिः। अत्रापि दृङ्मात्रं किञ्चित् प्रदर्श्यते। आदौ तावत् ग्रहवेधार्थं भगोलं ब्रह्मोक्तविधिना विषुवद्लयक्रान्तिवलयकदम्बद्वयप्रोतवेध लयादिकं विपुलं गोलयन्त्रं कार्यम्। ततः तद्गोलयन्त्रं द्वादशाङ्गुलशङ्कुच्छाया साधितध्रुभाविमुखाक्षां सोन्नतयष्टिकं जलशुद्धिक्षितिजवलयं स्थापयेत्। अत्र रात्रौ गोलमध्यचिह्नगतया दृष्ट्या रेवती दक्षिणतारां विलोक्य क्रान्तिवलये यो मेषादिः तं तत्समं निवेश्य मध्यगत्यैव दृशा ग्रहं विलोक्य तद्ग्रहोपरि कदम्बप्रोतं वेधवलयं च अस्माभिः निवेशनीयम्। एवं रूपेण इत्येतेषाम् उक्तानां चक्राणां निवेशनं कृते सति तस्य
क्रांतिवृत्तस्य च यः संपातः तस्य रेवती तारास्थानस्य च तावानेव तात्कालिकः लंबन संस्कृत स्फुट ग्रह। अथ क्रांतिवृत्तस्य ग्रह बिंब मध्यस्य च यावदंतरम तावानेव तस्य विक्षेपः कथितः। ततः पुनः षष्ठी घटिकानन्तरं ग्रहः तथैव वेधनीयः। एवं द्वितीय दिने लंबन अवन संस्कृत स्फुट ग्रहं ज्ञात्वा तयोर यदंतरं तत्र वेधेन वेधकालिकं लंबन खंडांतरं प्राक कपाले विशोध्य पश्चात कपाले संयोज्य च निष्पादितं यत् तत् तद्दिन स्फुटिः स्फुटगतिः इति। एवं आभगणांतं गतयः प्रतिवासरं गेयाः। अथ यस्मात् तंत्रात् आनीता ग्रहगतिः तत्र तद्ज्ञातगति समाना स्यात् तदा तदेव तंत्रं प्रमाणम् इति। तदन्यानि कालांतरे प्रमाणानि भविष्यन्ति इति उपलब्ध्यनुसारी बीजापनयम् आवश्यकमेव। इदानीं विषयेस्मिन् आचार्य भास्करेण बीजोन्नय ग्रंथे किंचित् प्रतिपादितमेतस्मिन् विषये। तच्च यद्यपि पूर्वमपीदं संक्षेपादुक्तमागमोक्तदिशा नैतावतैव कश्चित् दृक्करणैक्याय कल्पे गणकः। दृक्करणैक्यविहीनाः खेटाः स्थूला न कर्मणामर्हाः अत इह तदर्हतायै तात्कालिक बीज विस्तरं वक्षे इति। पूर्वमेव अयम् बीज संस्कारः आगमोक्त दिशा आगम शास्त्रोक्त पद्धत्या उक्तः। कश्चित् गणकः न एतावतैव दृक्करणैक्य विहीनाः कल्पते। अस्मात् कारणात् दृक्करणैक्य विहीनाः ग्रहाः स्थूलाः भवन्ति तथा च धर्मानुष्ठानादि कर्मणि अनुपयुक्ताः भवन्ति। अत एव दृक्करणैक्यतायै धर्मानुष्ठान उपयोगितायै च तात्कालिक बीज विस्तरं वक्ष्ये इति। अत एव आचार्य भास्करेण अग्रेपि विषयेस्मिन् महत् प्रतिपादनं कृतं। तत् प्रतिपादनं सूक्ष्मतरमपि विद्यते यतः अवधानेन अस्माभिः तज्ज्ञेयम्। पातारवेस्तामसकीलकाख्यास्तेषां समाकर्षणतश्शशाङ्कः तत्तङ्गशक्तिश्च निजस्वभावं विहाय नित्यं विषमत्वमेति। चन्द्राच्च तद्योगवियोगतश्च साध्यं हि भाद्यं विषमं यतस्यात् तस्माद् विधोरत्र विशुद्धिशुद्ध्यै विस्तार्यते बीजफलक्रियेयम्। इदानीं चन्द्रमात्रस्य विस्तारतो बीजसंस्कारकथन हेतुमाह इति। पाता रवेरिति कर्माः कालसाधने चन्द्रस्यैव विशेषोपयोगात् तस्यैव वैषम्यातिरेकाच्च तद्बीजकर्मैव अत्र प्रपञ्च्यते इति स्पष्टम् उक्तमत्र भास्कराचार्येण। अग्रे च यदि वयं चिन्तयामः एकेनैव पुंसा समस्तग्रहाणां भगणान्तं प्रवेधो नहि शक्यते। मया व्यासात् समासाच्च यथोपलब्धम् आदरणीयमेतत् प्रोक्तमिति। यथा इदानीं ग्रहान्तराणाम् उपयोगातिशयाभावेऽपि प्रत्ययार्थं वा जातकादिफलज्ञानार्थं वा बीजकर्म कुतो न विस्तारितम् इत्यपि आह। अथ यद्येवमुच्यते गणितस्कन्धः उपपत्तिमानेव अवगम्यः तदेव तस्य प्रमाणमपि। उपपत्याये सिद्ध्यन्ति भगणाः ते ग्राह्याः तदपि न। यतोति प्राज्ञेन पुरुषेण उपपत्तिः ज्ञातुमेव शक्यते न तया तेषां भगणानां यत्ता कर्तुं शक्यते। पुरुषायुषोऽल्पत्वात् उपपत्तौ तु ग्रहाः प्रत्यहं यन्त्रेण वेध्याः। भगणान्तं यावत् एवं शनैश्चरस्य तावद्वर्षाणां त्रिंशता भगणः पूर्यते मन्दोच्चानां तु
वर्ष शतैरनेकैः। अतो नायमर्थः पुरुषसाध्य इति। अतएव भास्कराचार्येण बीजोपनये कथितं एकेन पुंसा निखिलग्रहाणामन्तःप्रवेधो नहि शक्यते तः व्यासात् समासाच्च यथोपलम्भं प्रोक्तं मयेत्यादयदरणीयमेतत्। भवतु नाम इदानीं यः विषयः कथितः तत्र प्रवेशार्थम् अस्माभिः पाठेस्मिन् केचन पारिभाषिकपदानामपि ज्ञानम् अपेक्षितं भवति। अनेन विशिष्टरूपेण प्रयुक्ताः ये पारिभाषिकशब्दाः तेषाम् अभिज्ञानं पाठेन सह सम्बन्धश्च कथं विद्यते इति ज्ञानं सुकरं भवति। अतः सर्वप्रथमं विषुवद्वृत्तं। तर्हि ध्रुवस्थानान्नवत्यंशैः कृतं वृत्तं विषुवद्वृत्तं कथ्यते। तदेव विषुवद्वृत्तं नाडीवृत्तमपि कथ्यते। द्वितीयं क्रान्तिवृत्तं। कदम्बस्थानान्नवत्यंशैः कृतं क्रान्तिवृत्तं भवति। क्रान्तिवृत्ते सूर्यः भ्रमति। तृतीयं कदम्बप्रोतवृत्तं। ग्रहाद्युपरिगतं वृत्तं यस्मात् स्थानात् प्रवृत्तं भवति तद्वृत्तं तत्स्थानप्रोतवृत्तम् उच्यते। यथा कदम्बस्थानात् ग्रहाद्युपरिगतं वृत्तं तत् कदम्बप्रोतवृत्तं भवति। तथैव एतस्य वृत्तस्य स्वरूपम्। इदानीं भगणः। द्वादशराशीनां भोगकालः एको भगणः कथितः। पातः। क्रान्तिविमण्डलवृत्तयोः संपात एव पातः उच्यते। क्रान्तिवृत्ते तु सूर्यः भ्रमति, विमण्डले च चन्द्रस्य भ्रमणक्षेत्रम् इति अस्माभिः अवधानेन ज्ञातव्यम्। इदानीम् अस्य पाठस्य सम्बद्धः कश्चन चिन्तनरूपकः वृत्तचित्रमिति वयं चिन्तयामः। आदौ भगणाः, तत्र च कल्पभगणाः, कल्पसावनदिनानि, अहर्गणः, मध्यमग्रहः, मध्यमा गतिः इत्येते विषयाः विशेषेण पाठेऽस्मिन् अस्माभिः चर्चनीयाः। इदानीं कल्पकुदिनैः अर्थात् कल्पसावनदिनैः यदि ग्रहस्य कल्पभगणाः वा लभ्यन्ते तदा एकेन कुदिनेन किम् इति एकस्मिन् तद्ग्रहस्य मध्यमा गतिः सञ्जायते। ततो यदि एकस्मिन् सावनदिने इयं ग्रहगतिस्तदा अभीष्टसावनाहर्गणे किमिति फलं भगणादिको मध्यमग्रहो भवेत्। भवतु नाम इदानीं पाठसम्बद्धः शास्त्रे गदितः मूलश्लोकः। बेलाहीनेन्तरं यत्तद्बीजं मत्वैककालजं कर्माह खचरं शुद्धं नाशयन्त्यधमा बलात्। इत्थं संक्षेपतः प्रोक्तं विस्तरोऽस्यान्यशास्त्रतः। अयं च मूलश्लोकः विशेषेण बीजसम्बद्धः। तस्मिन् विषये सरलार्थः किञ्चित् चिन्तनीयः। वदन्ति अधमाः, बलात् बेलाहीने अन्तरं यद् तद्बीजं मत्वा एककालजं कर्माह खचरं शुद्धं नाशयन्ति। इत्थं संक्षेपतः अस्य अन्यशास्त्रतः विस्तरेण प्रोक्तम्। अथ इदानीं बीजकर्म द्विधा विभज्य तल्लक्षणमाह। तयोर्यथा बीजमिति बीजसादृश्याद् बीजव्यवहारः तच्च द्विविधम्, स्थिरं चरं चेति। सामान्यतो विशेषतश्च शास्त्रैकसाध्यत्वं स्थिरलक्षणं, सामान्यतः शास्त्रावगतत्वे सति विशेषतो दृक्साध्यत्वं चरलक्षणमिति। शिष्टं यद्विद्यते तत्तु स्पष्टम्। सामान्यलक्षणं तु कालविशेषानियत दृक्कर्म वैषम्यापादकत्वम् इति बोध्यम्। भवतु नाम तर्हि शास्त्रे अग्रे च किं वचनम्? तयोर्यथा बीजमुषन्ति लोके फलस्य जन्यं जनकञ्च तद्वत्
अत्रापि दैवज्ञ गणागुणेन सादृश्यतो बीजमुशंति बीजम्। यत्कारणं बीजमिदं स्थिरं स्यात् तच्छास्त्र गम्यं समयेषु योज्यं यत्कार्य बीजं चरमेतदाहु तत्संस्क्रिया सा सुधियावगम्यम्। तत्रापि इदानीं स्थिरस्यापि बीजत्वे विरोधाभवम् आह बीजम् इति। स्थिरं बीजं कालविशेषे मन्दफलादि हेतुभूतं सत् वैषम्यापादकं स्वतोऽपि भवति। कालविशेषेषु च कुसूलस्थबीजवत् निर्विकारतयैव स्थितत्वात् फलान्तरार्थमपि न भवति, स्वतोऽपि वैषम्यं नापादयति। किन्तु शास्त्र एकवद्येतया शक्तिरूपेणैव अवतिष्ठते। तस्मात् स्थिरत्वबीजत्वयोः विरोध इति भावः भवतु, अत्र उपलब्धिरेव वासना। इदानीम् अग्रिमं च शास्त्रकथितं प्रमाणं श्लोकरूपेण पश्यामः। यत् बीजं हि नैजाङ्कुरशक्तियुक्तं स्वशक्तिमात्रेण यथा कुसूले तथा स्थिरं तिष्ठति निर्विकारं कदाचिदेति प्रपुलं विकारं। नाम श्लोकेस्मिन् अस्माभिः किञ्चित् सरलार्थरूपेण अस्य भावः ज्ञातव्यः। यथा इदानीं तं कालविशेषं स्वोपलब्धेन केनचित् अवच्छेदकेन निरूपयन्नाः यदा चरमिति, यदा स्थिरं बीजं स्वकार्यतो दृग्योगमुपयाति तेन चरबीजं स्वरूपत एव नाश्यते। अतोऽस्य चरत्वं कालविशेषाभावत्वं च। इदानीं कथ्यते यदा चरबीजमुत्पन्नं स्वकार्यतो तर्हि तस्य दृग्योगं भजते, तदा स्थिरं बीजं तेनैव प्रतिबद्धशक्तिकं स्वरूपमात्रेण तत्रैव अवतिष्ठते, न कार्यकरं भवति। अतोऽस्य स्थिरबीजत्वम् एतदुक्तं भवति। आगमेषु स्थिरबीजमात्रस्य विशिष्टाम्नानात् कृतयुगान्ते स्थिरबीजमेवोपलब्धमिति निश्चीयते एव। चरबीजस्य रविचन्द्राभ्यां विस्रंसनं भविष्यति इति भविष्यत्वेनैव उक्तत्वात् चरबीजं तदानीं नासीदिति च निर्णीतम्। अस्मत्परीक्षाकाले तु स्थिरबीजं नोपलभ्यते, तत्संस्कृतं ग्रहाणीतग्रहणग्रहयुद्धादीनां दृक्संवादात्। भविष्यत्वेन सामान्येन यदुक्तं चरबीजं तदेवेदानाम् उपलभ्यते, तत्संस्कृतग्रहाणीतग्रहादीनामेव दृक्तुल्यत्वात्, अतः अनयोः परस्परविरोधावगमात् अनयोः एकाभावकाले अपरस्य प्रवृत्तिरिति निश्चीयते अवश्यमेव इति। अत्र मन्ये इत्यनेन स्वनिर्णयस्य अविश्वसनीयता सूचिता, ततश्च अनन्तरकालिकैः इदं परीक्ष्यैव विश्वसनीयमिति दर्शितम्। यतोऽस्मिन् शास्त्रे तत्रापि बीजकर्मणि उपलब्धिरेव प्रमाणम् इति। तच्च कथमिति शास्त्रवाक्यं द्रष्टव्यम्। यदाचरं बीजमुपैति योगं तदा स्थिरं तत् प्रतिबन्धशक्तिः, यदा स्थिरं योगमुपैति बीजं तदाचरं नाश्यतीति मन्ये। अत्र हि चन्द्रचरबीजे क्रियाद्वयं वर्तते। एकक्रियायां परमफलम् अष्टसप्ततिकलाः, अपरत्र च चतुस्त्रिंशत् कला। उभयोः केन्द्रवशाद् यत्र धनर्णयोः साम्येन मेलनं तत्र परमं फलं सद्वादशशतकलात्मकं भाति तत्रैव परमं भवति। तत्र व्यस्तयोस्तयोः पृथगुपलम्भः, तत्र प्रथमफलस्य प्रवृत्तिनिवृत्तिश्च तुङ्गादेव मन्दफलसमानयोगक्षमा। अनन्तरस्य तु स्फुटसूर्यस्थानां धनां युग्मे ऋणमिति प्रवृत्तिनिवृत्ती उपलभ्येते। अयमेव केषाञ्चित् चन्द्रस्यादि शीघ्रोच्चमस्ति भ्रमहेतुः, तदिदं सर्वं स्वोपलब्ध्यैव निर्णीतमिति। अग्रे च इदानीं चतुर्विंशति ज्यार्धानां क्रमात्
चरबीज फलपिण्डानाह रसा इति एतानि ज्याफलानि मन्दज्याफलेषु संयोज्य यथाक्रमं धनं ऋणञ्च कृत्वा अनेन धनऋण भावेन मध्ये कश्चन संस्कारः कर्तव्यः इति तदर्थं शास्त्रवाक्यमिदं रसा गुणेन्दु शशिलोचनै च भूभृत्करो कालगुणौ नवत्रिः शराब्धय रसश्चन्द्रशरा रसार्थाः पृथ्वीरसा बाणरसा गजागाः शून्याद्रयो बाहुगिरी च वेद तुरङ्गमा बाणहयाशराश्वाः रसाद्रयश्चाङ्ग हया हयाश्वा गजाद्रयश्चेति फलं ऋणे ऋणम् धने धनं मन्दफलेन संयुतम् इत्येव तावद् रूपकं शास्त्रवाक्यम्। अनेन वाक्येन का इति कर्तव्यता तस्याः इति कर्तव्यतायाः सकलमपि स्वरूपं स्पष्टं भवति। विशेषेण अत्र भास्कराचार्येण क्रमशः मन्दकेन्द्र वैषम्यांशोत्पन्नानां चतुर्विंशति ज्यानां चर बीज फलपिण्डाः कथिताः। क्रमशः इयं सरणिः अस्माभिः द्रष्टव्या। सरण्यां प्रथमपङ्क्तौ ज्यासङ्ख्या प्रथमत आरभ्य कथिता, द्वितीयं चरफलकला कथिता, तृतीयं पुनः ज्यासङ्ख्या पुनश्च चरफलकलाः क्रमशः कथिताः। इदानीं कथ्यते अस्य चरबीजसंस्कारस्य इति कर्तव्यतायां को हेतुः इति। तदर्थं तस्य हेतुत्वप्रतिपादनावसरे अयं सिद्धान्तः द्रष्टव्यः। यात्रा विवाहोत्सवजातकादौ खेटैस्फुटैरेव फलस्फुटत्वं स्यात् प्रोच्यते तेन नभश्चराणां स्फुटक्रिया दृग्गणितैक्यकृद्या इति। अथ इदानीं स्फुटाधिकारोक्तस्पष्टीकरणस्य चर बीजसंस्कारपर्यन्ततां ज्ञायितुं तदधिकारोपक्रमोक्तश्लोकेन प्रकरणं सङ्गमयन्नाह यत्रेति। प्रोच्यते सर्वैः शास्त्रैरिति प्रकारणिकोऽर्थः, या दृग्गणितैक्यकृत् सा स्फुटक्रिया इति योजना। अग्रे च पर्वावसानं हि कदम्बसूत्रस्थित्यर्धनाडी शशभृद्गृहे स्यात्, अबीजसंस्कारतिथेः समाप्तौ सा वै न दृष्टा न तदस्तदिष्टम्। अथ इदानीं केवलं हव्यकव्यादिकालानलनयनमात्रोपयुक्तं बीजसंस्कारणं ग्रहणग्रहयुद्धसमागमादीनामपि इदमावश्यकमिति पर्वावसानमिति। यतः अबीजसंस्कृतचन्द्रानीतपर्वान्ते कदम्बसूत्रस्थित्यर्थस्य अनुपलभ्य तत एव हेतोः स्थूलग्रहेण तिथ्याद्यानयस्य दुष्टत्वावगमात् तन्नेष्टमित्यर्थः। अथ इदानीं सूर्यग्रहणादीनामपि स्फुटतिथिसापेक्षत्वात् सूक्ष्मग्रहेणैव तिथ्याद्यानयनम् आवश्यकमित्याह सूर्यग्रह इति। भवतु नाम सूर्यग्रहे चन्द्रसमागमादौ तत्कालतिथ्यंश विशेषसाध्यम्, यल्लम्बनं तेन च सूक्ष्मखेटैस्तिथ्यादिकं नित्यवमिह प्रसाध्यम्। भवतु नाम चन्द्रसंस्काराणां प्रसङ्गे भारतीयज्योतिषनामकग्रन्थे श्रीशङ्करबालकृष्णदीक्षितमहोदयेन प्रतिपादितं यत् विधोराधुनिकं मन्दफलं 6.27 कलात्मकमितमस्ति। परं मध्यमस्पष्टचन्द्रयोरन्तरकारका अन्येऽपि हेतवः सन्ति, तस्मात् कारणात् कदाचित्तु मध्यस्पष्टचन्द्रयोरन्तरम् 8 अंशात्मकम् अथवा 8.5 कलात्मकं वान्तरं दृश्यते। अस्याय नयनाय स्पष्टचन्द्रसाधनाय प्रायः 40 संस्काराणाम् आवश्यकता भवति। एषु महत्तमः संस्कारः मन्दफलसंस्कारः। 4 संस्काराः तेऽपि महत्त्वपूर्णाः। तेषु एकः संस्कारः वैरेशियन् महोदयेन पाक्षिकः तैथुको वा नामकः संस्कारः कथितः। अस्योपकरणं चन्द्रस्पष्टरविः, पूर्णिमावास्योः अन्तरम् इदमुपकरणं 0.6 राशितुल्यं वा वर्तते। अतः संस्कार्य फलं शून्यं भवति।
एषु चतुर्षु संस्कारेषु द्वितीयः इक्वेशन नाम च्युति नामक कश्चन संस्कारः अस्योपकरणं संस्कृत चंद्र स्पष्ट रविः तच्चंद्र केन्द्रम् अस्य प्रथमं पदं पूर्णिमा दर्शयोरंतरं शून्यं वर्तते अर्थात् तदोपकरणस्य शून्यं चंद्रकेन्द्रम् अंश एव अवशिष्यते इदमुपकरणं राशित्रये नवके वा महत्तमं भवति तदा एतस्य मानं एककला विंशति विकलाश्च तावन्मितं वर्तते अतः पूर्णिमान्ते अमान्ते च चंद्रकेन्द्रे त्रिराशिमिते नवराशिमिते वा इवेक्षन् संस्कारस्य उपकरणमेतत् शून्यतः त्रिराशयः नवराशयः इक्वेशन संस्कारश्च एक अंशात्मकः विंशति कलात्मकः शून्यतः त्रिराशयः त्रिराशयः इक्वेशन संस्कारः एक अंशात्मकः विंशति कलात्मकः त्रिराशि केन्द्रे मंदफल संस्कारः षट् अंशात्मकः सप्तदश कलात्मकः तच्च ऋणात्मकः नवराशि केन्द्रे मंदफल संस्कारः षट् अंशात्मकः सप्तदश कलात्मकः तच्च धनसंज्ञकम् अतः पूर्णिमान्तकाले अमान्तकाले वा मन्दफलस्य इक्वेशन फलस्य च योगः धनात्मकः एकांशः विंशतिकलाः तच्च षडांशे सप्तदश कलात्मके माने हीने सति चत्वारः अंशाः सप्तपञ्चाशत् कलामितं भवति ऋणात्मके च तद् ऋणात्मकेऽपि तत् योजिते सति तावानेव चत्वार अंशाः सप्तपञ्चाशत् कलात्मकं मानमेव भवति तावादधिको नास्ति उपर्युक्त चतुर्षु संस्कारेषु यस्य मानम् एकादश कलामितं सूर्यपूर्वमेव तत् सम्पादितम् चतुर्थ संस्कारस्य मानं सप्तकला वर्तते उपर्युक्तं ऋणात्मक चतुर् अंशात्मकस्य सप्तपञ्चाशत् कलात्मकस्य तावन्मिते माने सप्तकला योजनेन फलं पञ्च अंशाः चत्वारः कलाः तावन्मितं समायाते चतुर्णां संस्काराणां मिश्रफलमेतत् चत्वारिंशत् संस्कारेषु इतराः पञ्चत्रिंशत् संस्कारा अतीव स्वल्पाः सन्ति अस्माकं सिद्धान्तग्रन्थेषु चन्द्रस्य परमं फलं चत्वार अंशाः षट्पञ्चाशत् कलाः ततः पञ्च अंशात्मकस्य षट् कलात्मकस्य च पर्यन्तं वर्तते अतः इदमतीव सूक्ष्मं प्रतिभाति इति अधुना तु इदं स्पष्टमस्ति यदस्माकं सौरमण्डलस्य मध्यकेन्द्रे सूर्यस्थितः ग्रहाश्च तं परितः दीर्घवृत्ताकारकक्षायां भ्रमन्ति ग्रहाणां गणनायां त्वनेकानां वैज्ञानिकानां योगदानं वर्तते अस्तु नाम इदानीम् अस्य विषयस्य सम्बद्धं क्षेत्रप्रदर्शनं किञ्चित् पश्यामः कल्पयाताः समाः नाम वर्षाणि यदि कलियुगमितवर्षैः भज्यन्ते तर्हि लब्धीयत् तत्शेषं पुनश्च तत्शेषं तावन्मितैः वर्षैः कलियुगात्मकवर्षैः हीने क्रियन्ते तर्हि तत् शेषम् एकमिति शेषशेषयोः लब्धीया तत् च अनयोः यः न्यूनः तत्तत् फलं द्विशतैः भज्यते तर्हि तल्लभ्यते तच्च फलं कलादिकमिति कलादिकं फलं क्रमशः त्रिभिः पञ्चभिः पञ्चभूभिः कराभ्यां गुणिताः कार्याः तथा सूर्य चंद्र गुरु शुक्र चंद्रोच्चेषु ऋणं कार्यं तदा प्राप्तफलम् इन्दुना दस्रबाणैः कराभ्यां कृतैः गुणिताः कार्याः तदनन्तरं भौमसौम्येन्दुपातारकेषु मंगल बुध चंद्रपात शनिषु क्रमशः योज्याः तदा तद्बीजकर्मसंस्कारः भवति अतएव आचार्य भास्करेण प्रतिपादितं खाभ्रखाकैर्हृताः कल्पयाता समाः शेषकं भागहारात् पृथक्पातये यत्तयोरल्पकं तद्विशत्या भजेत् लिप्तिकं फलं तत्त्रिभिः सायकैः पञ्चभिः पञ्चभूभिः कराभ्यां हतं भानुचन्द्रेज्य शुक्रेन्दुतुङ्गेश्वरणम् तावानेव इन्दुना दस्रबाणैः कराभ्यां कृतैः भौमि सौम्येन्दुपातारकेषु एवं क्रमात् भवतु नाम इदानीम् अस्माभिः बीजकर्मसम्बद्धविषयाः पाठेष्मन्
प्रतिपादिताः। अन्ते च सारांशरूपेण पाठस्यास्य किञ्चित् चिन्तनं कुर्मः। दिग्देशकालैर्बहुधा अनेकधा स्थूलानुपातैः तथा सुस्थूलया मध्यस्फुटीय अम्बरगोल शैग्रिमान्दोच्चपातादि विचित्रगत्या जनितानि गणितोद्भवानि सर्वाणि यानि अन्तराणि तन्मिश्रितं सदा एकमेव तत् बहुकालजं बहुअन्तरं भवति। यतो नृणां तज्ज्ञानम् अशक्यम्, अतोत्र तदन्तरं कस्य विधेः तथा च कुत्र तत्प्रदेयमिति तन्नलिकोक्तोऽपि न ज्ञायते। परन्तु मूला भास्कराचार्यलोके विद्वत्समाजे अहो कालान्तरं बीजकर्म इति अभिमानात् कथयन्ति इति अधस्तत् सत् नेति एवस्मिन् विषये यवनादागतमेतन्मिति मुनीश्वरो लिलेख। दिग्देशकालैर्बहुधान्तराणि स्थूलानुपातैर्जनितानि यानि मध्यस्फुटीयाम्बरगोलशैग्र्यं मन्दोच्चपातादिविचित्रगत्या सुस्थूलया स्युर्गणितोद्भवानि सर्वाणि तन्मिश्रितमेकमेव बहुवन्तरं स्यात् बहुकालजं च तज्ज्ञानं शक्यं हि नृणां यतोऽत्र। न कस्यान्तरं कुत्र च तत्प्रदेयं न ज्ञायते तन्नलिकोक्ति कोऽपि लोकेऽभिमानात् कथयन्ति मूढाः कालान्तरं बीजमहो ससत्तत् इति। द्वितीयः सिद्धान्तः ब्रह्मार्कचन्द्रैः स्वस्वसिद्धान्तेषु स्थिरसृष्टिरुक्ता, परन्तु तां सृष्टिं प्रतिक्षणं विलक्षणं ग्रहभ्रमणमार्गभेदान् नानास्थितिं दृष्ट्वा किमपि बीजाख्यं संस्कारविशेष्यं मत्वा स्वबीजस्य गतिं वदन्ति। तैः किं ज्ञातमित्याह न वेद्मि, अर्थात् तैर्युक्तिहीन एव उक्तमिति कथ्यते। ब्रह्मार्कचन्द्रैः स्थिरसृष्टिरुक्ता, प्रतिक्षणं तां च विलक्षणां च मत्वा स्वबीजस्य गतिं वदन्ति, ज्ञातं च किं तैस्तदहं न वेद्मि इति। तृतीयः, अदृष्टफलस्यैकादशी प्रभृतिव्रतस्य सिद्ध्यर्थं निर्णयार्थं यथा अर्काद्युक्तिः सूर्यसिद्धान्तानुसारतः कर्मं कुरु इति। अथ यद्दृष्टार्थं शुक्रोदयास्तशृङ्गोन्नति ग्रहणादिकसाधनार्थं गणितं तत् दृष्ट्युद्भवन्तः दृश्यगणनानुसारतः सदा कुरु इति। अदृष्टफलसिद्ध्यर्थं यथार्काद्युक्तितः कुरु गणितं यद्धि दृष्टार्थं तद् दृष्टुद्भवतः सदा इति। इदानीं पाठविषयेऽस्मिन् अस्माभिः सम्यक्तया अधीतं, तदुक्त्वा विरमामि। धन्यवादः।